अत विभूतिपादहं देशबन्धश्चित्तस्य धारणा तत्र प्रत्ययेकतानताध्यानं तदेवार्थमात्रनिर्भासं स्वरूपशून्यमेव समाधिः त्रयमेकत्र संयमः तज्जयात् प्रज्ञालोकः तस्य भूमिषु विनियोगः त्रयम् अन्तरङ्गं पूर्वेभ्यः तदभिबहिरङ्गं निर्बीजस्य व्युक्ताननिरोधसंस्कारयोरभिभवभ्रादुर्भावो निरोधक्षणचित्तान्वयो निरोधपरिणामः तस्य प्रशान्तवाहिता संस्कारात् सर्वार्थता एकाकृतयोः क्षयोदयौ चित्तस्य समाधिपरिणामः ततः पुनः शान्धोदितौ तुल्यप्रत्ययौ चित्तस्य एकाकृतपरिणामः एतेन भूतेन्द्रियेषु धर्मलक्षणावस्थापरिणामा व्याख्याताः शान्धोदितव्यपदेश्यधर्मानुपाती धर्मी क्रमान्यत्वं परिणामन्यत्वे हेतुः परिणामत्रयसंयमादतीतानागतज्ञानं शब्दार्थप्रत्ययानामितरेतरध्यासात् सङ्करस्तत्प्रविभागसंयमात् सर्वभूतरुदज्ञानं संस्कारसाक्षात्करणात् पूर्वजातिज्ञानं प्रत्ययस्य परचित्तज्ञानं न च तत्सालम्पणं तस्याविषयीभूतत्वात् कायरूपसंयमात् तद्ग्राह्यशक्तिस्तम्भे चक्षुप्रकाशासंप्रयोगे अन्तर्दानम् एतेन शब्दादि अन्तर्दानमुक्तम् सोपक्रमं निरुपक्रमं च कर्मदत्संयमात् अभ्रान्तज्ञानमरिष्टेभ्यो वा मैत्र्यादिषु बलानि बलेषु आस्तिबलादीनि प्रवृत्त्यालोकान्यासात् सूक्ष्मवियवहितविपरकृष्टज्ञानं भुवनज्ञानं सूर्यसंयमात् चन्द्रे तारव्युगज्ञानं ध्रुवे धद्गतिज्ञानं नाभिचक्रे कायव्युगज्ञानं कण्डकूपेक्षु पिपासा निवृत्तिः कूर्मनाट्यां स्थैर्यं मूर्धज्योतिषिसिद्धदर्शनं प्रादिभात्वा सर्वं हृदये चित्तसंवित् सत्त्वपुरुषयोरत्यन्तासङ्करणयो प्रत्ययाविशेषाद् भोगपरार्थत्वात् स्वार्थसंयमात् पुरुषज्ञानं ततः प्रादिभश्रावणवेदनादर्शास्वादवार्ताजायन्ते ते समाधौ उपसर्गाभियुक्ताने सिद्धयः बन्धकारणशैथिल्यात् प्रचारणचम्वेदनाच्च चित्तस्य परशरीरावेशः उदानजयाज्जलपङ्गकण्डकादिषु असङ्ग उत्क्रान्तिश्च समानजयात् प्रज्वलनं श्रोत्राकाशयो सम्बन्धसंयमात् दिव्यं श्रोत्रं कायाकाशयो सम्बन्धसंयमात् लघुतूलसमापत्तेश्चाकाशगमनं बहिरकल्पिता वृत्तिर्महाविदेहा ततः प्रकाशावरणश्रयः स्थूलस्वरूपसूक्ष्म अन्वयार्थवत्वसंयमात् भूतजयः ततो निमादिभ्रादुर्भावकायसम्पत्तद्धर्माणभिघातश्च रूपलावण्यबलवज्रसंहननत्वानि कायसम्पत् ग्रहणस्वरूपस्मितान्वयार्थवत्वसंयमात् इन्द्रियजयः तदो मनोजवित्वं विकरणभावप्रधानजयश्च सत्त्वपुरुषान्यताख्यातिमात्रस्य सर्वभावादृष्टा धृत्वं सर्वज्ञाधृत्वं च तद्वैराग्यातभिदोषबीजक्षये कैवल्यं स्थानि उपनिमन्त्रणे सङ्गस्मयाकरणं पुनरनिष्ठाप्रसङ्गात् क्षणदत्क्रमयो संयमात् विवेकजज्ञानं जातिलक्षणदेशैरन्यता अनवच्छेदात् तुल्ययोस्तदप्रतिपत्तिः तारकं सर्वविषयं सर्वथा विषयम् अक्रमं चेदि विवेकजं ज्ञानं सत्त्वपुरुषयोस्सुद्धिसाम्ये कैवल्यमिति इति पतञ्जलयोगदर्शने विभूतिपादो नाम तृतीयोऽध्यायः।